ॐ ह्रीं श्रीं क्लीं ऐं अर्हं वं हं हं सं तं पं वं वं मं मं अं हं सं सं दं दं पं पं झं झं झुं झुं छुं छुं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो नते भगवते श्रीमते। ॐ ह्रीं द्रौं मं पापं खण्डय खण्डय जयि जयि दह दह पच पच पाचय पाचय। ॐ नमो अर्हं झं झुं श्रीं हं सं जं बं राया सः क्षां क्षीं क्षुं क्षीं क्षीं क्षुं क्षं क्षं क्षः श्रीं ह्रां ह्रीं ह्रूं ह्रीं ह्रीं ह्रूं ह्रं ह्रा द्रां द्रीं द्रावय द्रावय नमो रति भगवते श्रीमते ठाठा। अस्माकं श्रेष्ठीमान गौरव जैन जी, रजनी जैन जी, मेरू जैन जी, संस्थान समस्त परिवार समस्त देखने वाले सुनने वाले अनुमोदना करने वाले सपरिवार श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शांतिरस्तु क्रांतिरस्तु कल्याणमस्तु स्वाहा। एवं अस्माकं श्रेष्ठीमान गौरव जैन जी, रजनी जैन जी, मेरू जैन जी एवं सपरिवारस्य सर्वकार्य सिद्ध्यर्थं सर्वविघ्न निवारणार्थं श्रीमद्भगवद् सर्व परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्रेष्ठीमान गौरव जैन जी, रजनी जैन जी, मेरू जैन जी सपरिवारस्य शांति भट्टारक पाद पाद पद्म प्रसादात् सद्धर्म श्रीमलायुरारोग्य वृद्धिरस्तु सद्धर्म शशिष परशिष ॐ विश्वादय श्री वर्धमान पर्यन्ताश्चतुर्विंशतिरन्तु भगवन्ता सर्वज्ञः परम मंगल नामधेय। अस्माकं श्रेष्ठी श्रीमान गौरव जैन जी, रजनी जैन जी, मेरू जैन जी सपरिवारस्य यहाँ मुत्र सिद्ध्यन्तर्वन्तु सद्धर्म कार्येषु इहाँ मुत्र सिद्धिं प्रयच्छन्तु न। ॐ नमो रति भगवते श्रीमते श्रीमत् पार्श्व तीर्थंकराय श्रीमद् रत्नत्रय रूपाय दिव्य तेजमूर्तये प्रभामंडल मंडिताय द्वादश सहिताय अनंत चतुष्टय सहिताय समूषण केवल ज्ञान लक्ष्मी शोभिताय अष्टादश दोष रहिताय षट्चत्वारिंशत् गुण संयुक्ताय परमेष्टि पवित्राय सम्यक् ज्ञानाय स्वयं भूमि सिद्धाय बुद्धाय परमात्मने परम सुखाय महिताय अनंत संसार चक्र प्रमर्दनाय अनंत ज्ञान दर्शन वीर्य सुखास्पदाय त्रैलोक्य शंकराय सत्य ज्ञानाय सत्य ब्रह्मणे बृहत् मंडल मंडिताय ऋषि आरिका श्रावक श्राविका प्रमुख चतुसंगोप शर्वनाशनाय गादि कर्म क्षयंकराय अजराय वाय अस्माकं श्रेष्ठ श्रीमन् गौरव।